Oh परम विदुषो यद सदृशी सुतिर्ब्रदीना तदवसन्ना गिरा अथा वाच्य सर्वस्वतिपरिणावधि मम पेश स्त्रो हर परिकरः कस्य स्तोत्तव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्वीताच परमृत निर्मत स्तव ब्रह्म किंवा गसुरगुरोस्मयपदम ममता गुणकथन पुण्य पुना पुराथन बुद्धिर्व्यवसिता तनुषु अभव्या नामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहेके जडदियः यः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतक्यैश्वर्यै त्वय नवदसोऽस्तो हतदियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः ो वा कुर्या भुवनजनने कः परिकरो यतो मन्दास्त्वं प्रात्यमरवरसंशेरत इमे पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमद पथ्यमिति च रुचीनां वैचित्रान् ऋजुकुटिलनानापथजुषां नृणामेको गम्यस् पयसा पयसामर्णव इव महोक्ष खटपांगम परशुरजिनम भस्म पणिनः कपालम चेतीय तव वरद तंत्रोपकरणम सुरास्तां तां रुद्धिं तु भवत् भूप्रणिहितां नहि स्वात्मा रामं विषय ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं करो द्रव्या द्रव्ये जगति गदती व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुव जिह्वेमि त्वां न खलु ननु दृष्टामुखरत दापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहु न भुतरणकण्डूपरवशा शिरःपद्मश्रेणी रचितचरणाम्बोरुहबले स्थिरायास्त्वद्भक्ते श्रीपुरहरविस्फूर्जितमिदम् त्वत्सेवा समधिगतसारम्बुजवनं बलात्कैलासेऽपि त्वददिवसतो विक्रमयत अलभ्या पाताले चलसचलितां गुष्ठशिरसि प्रतिष्ठा त्वय्यासीद् ध्रुवमुपचितो मोह्यति खल रुद्रिं सुत्राणो वरदपरमो चैरपि सति मदश्चक्रे बाणः परिजनविधेयत्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयो न कस्यापुण्यत्यै भवति संहृतवतः सकल्माषः सिद्धा था नहीं वा नरे निवर्तन्ते नित्यं जगती जैनो यस्य विशिखा सपश्चनि शत्वा मितरसूरसाधारणम् भुत स्मरह स्मर्तव्यत्मा नहीं वा शिशुपात्य परिभवा बाधा खाता व्रजति सहसा संशय पदम पदम विष्णु भ्राम्य भुज परिघरूण ग्रह गणम मुहूर्तौस्थ्यम या यनिपुट जटा ताड़ित जगद्रक्षायित्वं नटसि विपुता यद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वारायः पृषतलदुदृष्टशिरसिते जगद्वीपापारं जलदिवलयं तेन कृतमी ज्यनिन्नैवोन्नेयं द्रुतमहिमदीव्यं तव वपुः विस्ते साहस्रम कमल बलि माधाय पदयो यदे को ने तस्मिन निजमुदाहरण नेत्र गतो भक्तुत्रे का परिणति मसो चक्र वपुषा त्रयानाम रक्षा तो सुप्ते जाग्रमसी फलोगे क्रतुमताकर्मा प्रधल पुषारातनम अतस्व संप्रेक्ष्य क्रतुषुफलदानभुव श्रुतौ श्वां बद्वा दृढ़ कर्मसुजन दक्षो दक्षः क्रतुपतिरधीशस्तनुभृता मृषीणार्मार्द्विज्यं शरणरसदस्यासुरगणा क्रतुभ्रेषस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विधुरमभिचाराय हिमखः धनुष मन्हाय तृणवत् पुरह प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरत देहार्ध घटना दवैति बतावरदमु बतवरदमु श्मशानेष्वा पीडा स्मरहरपिशाचा सहचरा शिताभस्मालेप स्रगपि नुकरोति परिकर अमङ्गल्यं शीलं तव भवतु नामैव अखिलं तथापि स्म वरदपरमं मंगलमसी। पुनः प्रत्यक्चित्ते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिना भवान् Thank you. शरणदगृणात्योमिति पदम् भवः शर्वो रुद्र पशुपतिरथोगः सहमः तथाभिमेषानां विजयनविधानाष्टकमिदम् अमुष्मिन् प्रत्येकम्